ಮುದಾಕರತಮೋದಕ ಸದಾ ವಿಮುಕ್ತಿಸಾಧಕ ಕಲಾಧಾರವಸಂತಕ ವಿಲಾಸಿ ಲೋಕರಕ್ಷಕಂ ಅನಾಯಕೈಕನಾಯಕಂ ವಿನಾಶಿತೆ ಬದೇತಕಂ ನತಾಶುಭಾಶುನಾಶಕಂ ನಮಾಮಿತ विनायकम नमामित विनायकम। आज मंडे थोड़ा शिव का स्तुति पढ़ती हूँ। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे हरे। वंदे शंभुं उमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतितं वंदे सूर्यशशङ्कवाहिनयनं वंदे मुकुन्दप्रियं वंदे भक्तजनाश्रयचं वरदं वंदे शिवशङ्करं गौरीजप। ॐ नमः शिवकान्ताये, ह्रीं नमः शिवशक्ते, श्रीं नमो जगत्तं वन्दे मम भूयान्यं नोरतम् इंद्राक्षी द्विभुजा देवीं वन्दे वस्त्रध्यवयनित्वात्वं वामहस्ते वज्राधारं दक्षिणेन वरप्रदम् इंद्राक्षी युवतीं देवीं नानालङ्कारभूषितं प्रसन्नवदनं भोज्जवम् अप्सरोगणा सेवितम्, अप्सरोगणा सेवितं त्रिदला श्रीगुणाकारं त्रिनेत्रान्तं च त्रिआयुधं त्रिजन्मपापसंहारम् एकबिल्वासिवर्पणम् अन्नपूर्णेश्वरी सूत्रं नित्यानन्दकरि वरभयकरि सौन्दर्यारत्नाकरि निर्धुताकिल्लघोरपावनाकरि प्रत्यक्षमहेश्वरी प्रलय धमवनाकरि काशीपुरधीश्वरी मातन्नपूर्णेश्वरी कृपावल्लभनकरि मातन्नपूर्णेश्वरी चन्द्रष्टस्वविशन्ति नाम सूत्रम् अस्य श्रीचन्द्रष्टविशन्ति नाम सूत्रस्यं गौतम ऋषि विराटं चन्दां सोमदेवता चन्द्रास्तप्रीतार्थ जपे युनियोगं चन्द्रशास्यणो नमानि शुभदानि मयिपते यानि श्रुत्वा नरो दुःखानुच्यते नात्र संशयं सुधाकरस्य सोमस्य गौरव्यमुकुन्दप्रिया लोकप्रिया शुभ्रभानुषचन्द्रं रोहिणीपति रोहिणीपति शशिहिमकरो राजाधिराजो निशाकर अत्रेय इन्दुसिता शुरोषादिशकलानिधि चैव त्र्यक्चोरमभ्रात क्षीरोद्धानवसम्भव नक्षत्रनायक शम्भो शिरासूड्यमणिर्विभो तापहर्ता नभो दीपो नमानि तानि अपठेतं प्रत्यक्षभक्तिसंयुक्तश्च पीडा विनश्यति तदिने च पठेद्दस्यु लभ्यते सर्वा समीहितं ग्रहादीना च सर्वेषां भवेत् चन्द्रबलं सदा
इति विशन्ति नामसूत्रं सम्पूर्णं लिङ्गाष्टकमिदं ब्रह्ममुरारीसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवमुनिप्रवर्तितलिङ्गं कामदहनकरुणाकरलिङ्गं रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् सर्वसुगन्धसुसेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं कनकमहामणिभूषितलिङ्गं मणिपतिवेष्टितशोभितलिङ्गं दक्षसूयाज्ञानविनाशकलिङ्गं ब्रह्मा सदाशिवलिङ्गं नमः कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसुशोभितलिङ्गं सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवगणार्चितसेवितलिङ्गं भाव्यभक्तिविरेवचितलिङ्गं दिनकरकोटिप्रभकरलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमुद्रकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं सुरगुरुसुरवरो शोभितलिङ्गं सुरवनपुष्पसदार्चितलिङ्गं परमात्मकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं लिङ्गष्टकमिदं पुण्यं यः पठेत शिवसन्निधौ शिवलोकामाप्नोति शिवनेशः मोदते इति श्रीलिङ्गष्टकसूत्र सम्पूर्णम् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्णार्पणमस्तु कृष्णार्पणमस्तु।